गणपति मंगलाष्टकं गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नञ्जादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलं सुमुखाय सुषुण्डाग्रोक्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलं चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानर्धतारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वञ्चाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलं श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकम्।